हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 32तमं दिनम्। अस्तु, अत्र अवङ् स्फोटायनस्य एतत् सूत्रं वयं दृष्टवन्तः। तत्र अवङ् इति अवङ् आदेशः भवति, स्फोटायनस्य इति वैयाकरण नाम। अत्र अवङ् इत्यत्र अस्माभिः किञ्चित् चिन्तनम् आवश्यकम् इति वयं दृष्टवन्तः। किमर्थम् इत्येतत् तत्र अवङ् इत्यत्र ङकारः इत्संज्ञकः। अत्र पूर्वम् अस्माभिः दृष्टं यत्र ङकारः इत्संज्ञकः भवति तत्र ङिच्छ इत्यनेन स्थानिनः अन्तिमवर्णस्य स्थाने सः आदेशः भवति इति दृष्टम्। अत्र अवङ् इति आदेशः, अवङ् आदेशः गो शब्दस्य अवङ् आदेशः भवति इति अत्र उच्यते। विकल्पेन अवङ् आदेशः गो शब्दस्य भवति। अत्र प्रश्नः कः? गो संपूर्ण गो शब्दस्य अवङ् आदेशः भवति वा, अन्तिमस्य भवति वा, अथवा आदिवर्णस्य भवति वा इति चेत् अत्र अवङ् इत्यत्र ङकारः इत्संज्ञकः, तेन ङिच्छ इति सूत्रेण अन्त्यस्य आदेशः भवति इति अत्र ज्ञायते। So just to conclude that avanga happens, avang adesha happens at the end of the go shabda, we need to study all four sutrams there. So idanim atra go agram iti swikurumah. अत्र गो अग्रम इत्यत्र स्फोटायनस्य मतेन किं भवति? अवङ् आदेशः भवति विकल्पेन। अत्र अयम् अवङ् आदेशः गो शब्दस्य अन्तिमवर्णस्य ओकारस्य स्थाने भवति, तेन गकारः अवङ् अग्रम् इति स्थितिः। ओकारस्य स्थाने अवङ् आदेशः इदानीं योजयन्तु। गवाग्रम् इति भवति। तत्र ङकारस्य ईत् संज्ञा भवति, तेन गवाग्रम् इति रूपम्। इदानीम् अग्रिमम् उदाहरणं गो ओदनम् इत्यत्रापि गव ओदनं गवौदनम् इति भवति। अत्रापि ओकारस्य स्थाने अवादेशः कृतः, अतः गकारः अवङ्, पुनः ङकारस्य संज्ञा, अतः गौ गव इति रूपम्, अत्र गवौदनम् इति रूपम्, अतः गवाग्रं गवौदनम् इति रूपम्। अत्र विशेषः कः इति चेत् अत्र एकं स्मर्तव्यं, यत्र यत्र वैयाकरणनाम पाणिनिना उल्लिख्यते तत्र सर्वत्र तत् कार्यं विकल्पेन भवति इति ज्ञातम्। अत्र पश्यामः चेत् सर्वत्र विभाषा गोः इत्यत्र विभाषाशब्दः, तस्मात् विभाषाशब्दः अपि अत्र अनुवर्तते खलु, तेन एतत् कार्यं विकल्पेन भवति खलु। किमर्थं पुनः तत्र स्फोटायन इति वैयाकरणस्य नाम उल्लेखः इति चेत् तत्र पूजार्थम् इति उत्तरम् अवगम्यते मन्ये। अत्र पूर्वमेव विभाषा इति शब्दः अनुवर्तते, तेन एव विकल्पेन एतत् कार्यं भवति इति ज्ञायते। तथापि अत्र वैयाकरणस्य नाम किमर्थम् अस्ति इति चेत् तत्र पूजार्थम् इति उच्यते। जस्ट टू गिव हानर टू दैट वैयाकरण, he has included the name स्फोटायन to it. परन्तु यत्र यत्र एतादृश विभाषा अथवा विकल्पार्थशब्दानाम् अनुवृत्तिः यत्र यत्र न भवति, तत्र यदि कस्यचित् वैयाकरणस्य नाम भवति, तत्र तु विकल्पार्थेन एव सः शब्दः प्रयुक्तः इति स्वीकरणीयम्। So if anywhere the vibhasha or va or bahulam, any other such words are not followed from the previous sutrams, but Panini uses the vaiyakarana name, so in those places that word is used for the vikalpartha. But wherever the vikalpartha comes from the previous sutram and still he mentions the vaiyakarana name, so in those cases it is for honor, it's for pujartham. अयम् एकः विषयः। अत्र द्वितीयः विषयः पदान्तात् इत्यपि दत्तम्। अत्रापि पदान्तात् इति दत्तम्। अत्र उदाहरणम् एकं पश्यामः। गो शब्दस्य षष्ठी एकवचन प्रत्ययः वर्तते, इ इति प्रत्ययः। तत्र अत्र अवङ् आदेशः न भवति, यतः अत्र गो शब्दः पदान्ते नास्ति। अत्र इ प्रत्यये योजनात् परमेव तत् पदं भवति, तस्मात् पूर्वम् अत्र यः गो शब्दः अस्ति सः शब्दः पदं नास्ति। अतः पदान्तात्
इति अस्ति इति कारणेन अस्य सूत्रस्य प्रसक्तिः अत्र न भवति. अतः अत्र अवादेशः भवति, तेन गवि इति रूपम्. So this is just an example why the padanta shabda is used in the sutra. This is for padanta, and again atra vibhasha iti shabdah anuvartate खलु. तेन किं ज्ञायते इति चेत् अस्माभिः यत् पदम् अत्र दृष्टं गवाग्रं गवौधनम्, एतत् पदद्वयमपि विकल्पेनैव भवति. तर्हि विकल्पाभावे किं रूपं भवति चेत् यथावत् तत्र सर्वत्र विभाषा गोः इत्यनेन सिद्धं रूपद्वयं तत्र भवति विकल्पेन. अतः गवाग्रं गोवाग्रं गोग्रम् एवं रूपत्रयं तत्र भवति. सो गोग्रम् इस् द रेग्युलर् एङ्गः गोग्रम् इति पुरुरूपसन्धिः, पुनः गोअग्रम् इति सर्वत्र विभाषा गोः, पुनः गवाग्रम् इत्येतत्तु अवङ्स्फोटायनस्य. अस्तु, इदानीं तद्वत् एव अग्रे गवौदनम् इत्यत्र रूपद्वयं भवति. अत्र गवोदनम् इति यान्तावान्तादेशे कृते गवोदनम् इति भवति. तद्वत् एव विकल्पेन अवङ्गादेशे कृते तत्र गवौदनम् इति रूपं भवति. अत्र रूपद्वयम्, अत्र रूपत्रयं भवति. अतः एव विभाषा इति शब्दः भवति. यदि विभाषा शब्दः न भवति तर्हि गवाग्रं गवौदनम् इति एवम् एकमेव रूपं स्यात्. तत्र अत्र पुनः एकः विशेषः कश्चन वर्तते. अत्र गो अक्ष इति स्वीकुर्मः. अत्र अवङ्गादेशः तत्र भवति, तेन गवाक्ष इति रूपम्. अत्र स्मर्तव्यम्, अत्र गवाक्ष इत्यत्र रूपत्रयं न भवति. अत्र गवाक्षम् अथवा गवाक्ष अथवा गोअक्ष गोक्ष एवं रूपत्रयं न भवति. तत्र गवाक्ष इति एकमेव रूपं भवति. तत्र विभाषा इत्यस्य कार्यं न भवति. यद्यपि तत्र सूत्रे विभाषा अस्ति, परन्तु गवाक्ष रूपसिद्ध्यर्थं तत्र विभाषा इत्यस्य कार्यं नैव भवति. तत्र सर्वदा अवङ्गादेशः अवश्यं भवति. एवं यत्र यत्र यद्यपि विभाषा अस्ति तत्र तथापि तत्र विकल्पेन कार्यं नैव क्रियते. तादृशी विभाषा व्यवस्थिता विभाषा अथवा व्यवस्थित विभाषा इति कथ्यते. The vibhasha, even though it is vibhasha, in the place of gavaksha, this vibhasha is vyavasthita vibhasha. That means there is no other option. You have to follow only avangadesha here and derive the form, that's gavaksha. This is just for information. So it's not in our Laghu Siddhanta Kaumudi, but the vyavasthita vibhasha is where the Vaikalpik Rupam will never take place. Even though there are multiple options, but still we go with only one option that is already prescribed in the language, and such a vibhasha is called as vyavasthita vibhasha. So these are the few examples here on the avangsphotayanasya. Astu, dhanyavadaha, vayam agrimakakshayam melishyamah.